गोपाल सहस्रनाम स्तोत्र ध्यान। ओम कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकसनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहू भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्र शर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावहः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामे कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलासुरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिव शिव तमोभेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापति कुलग्रामे धामे ब्रह्मसनातनः रेवती रमणो रामश्चञ्चरश्चारुलोचनः रामायण शरीरोऽयं रामे रामः श्रियपतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधाराध इतो राधि राधाचित्तप्रमोदकः राधारति सुखोपेतो राधामोहनतत्परः राधावशीकरो राधाहृदयाम्भोज षट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधासञ्जातसम्प्रीति राधाकामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चन्द्रकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपी करुणानिधिः कोलाहलो हलिहाली हेलिहलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधोमलः नागो नवाम्भो विरुदो वीरहावर्दो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः
परशुरामावचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावास्तत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्षो रक्षो वंशविनाशनः वामनो वामिनीभूतो वमनो वमनारोहः यशोदानन्दनः कर्ता यमुलार्जुनमुक्तिदः उलूखले महामानी दामबद्धः वहीशमी भक्तानुकारी भगवान् केशवो चलधारकः केशिहा मधुहा मोहि वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंचमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्यश्चन्द्रकोटिशुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलाकमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभपुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारिचक्षोभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधीपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिब्धिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिकूलः केशीकंसवधूमरः माधवो मधुहा माधवी माधविको माधवो मधुः मुज्जाटवीगाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा ताल्लवनोद्देशी भाण्डीरवनशङ्कः तृणावर्तकथाकाली वृषभानुसुतापतिः राधाप्राणसमो राधा वदनाब्जमधुवृतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोः गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तोवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुरतक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामुको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च बृहत्तादित्यः प्रभुः महादनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाढ्यो जालंधर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च वाडवो वाडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुनारूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयूस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवुरावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपी काल काली दमनकारकः
कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदा श्रीपति श्रीनिधिकृतिः हरिहरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विदुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनि स्यमन्तकमणि प्राज्ञो विघ्नो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धि वार्धिन्या सुमुखः प्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपाल रमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणीहरण प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः शुभः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभशास्ता प्रशस्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्ष कृष्णः कमललोचनः कृष्णकामी सदा कृष्ण समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गली मार्की शाखी वट पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदायुष एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्धिकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा राम कृपा रामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः हृदयो दिवो दिवसो दिव्यो भव्यो भावी भयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारिर्यमनो यामे यामविधायकः वंशुली पांचुली पांचुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रकामाली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिन्मणिश्चैव केदारोपदराश्रयः वदरीवनसम्प्रीतो व्यास सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विदूदयः चन्द्रो रवि शिवशूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीद श्रीदेवो देवकीसुतः श्रीपति पुण्डरीकाक्ष पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्द परमेश्वरः क्षणावनिः सार्वभौमौ वैकुण्ठो भक्तवत्सलः विष्णुः दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवशङ्करसनाशम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञ कमलारूपतत्परः ऋषिकेश पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः
वृन्दावनचराशोर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सकटासुरसंहारी बकासुरविनाशनः रेणुकासुरसङ्गात पूतनारेन्द्रकेसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीर शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो देवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षु पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः फुल्लारविन्दानयनश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हि बर्हावतंसकः मुरलीनिरधाल्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रो युगलः सोललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुर्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेत कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादियुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्द पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधाम तारको मूलकारणं षष्ठीसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियोदैत्य विकरश्चेन्दुशेखरः जरासन्दकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजीति लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडस्त्रिशो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभ सर्वशास्त्रविशारदः षण्गुणेश्वरसम्पन्न पूर्णकामो धुरन्धरः महानुभाव कैवल्यदायको लोकनायकः आदिमध्यान्तरहित शुद्धसात्विकविग्रहः असमान समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावज्ञ सच्चिदानन्दविग्रहः विश्वक्सेन सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञ सर्वधर्मपरायणः आपन्नार्थी प्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकप्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्य कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थश्च नन्दसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरद सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरद स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथोजयी अव्याहतबलेश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगीरत्पङ्कजावासो योगमायासमन्वितः नादिबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सूक्ष्मणामार्गसञ्चारी देहश्चान्तरसंस्थितः देहेन्द्रियमनप्राण साक्षिचेतप्रसादकः सूक्ष्म सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्र्यात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ शान्तो दान्तो गतकुमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् समस्तभुवनाधार समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः
नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमङ्गलः व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलशान्तविग्रहः गोपाङ्गानावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरचारशिखामणिः परं ज्योति पराकाश परावास परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्त्यानां प्रीतिदायकः भक्ताधीनमना पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौघनिक्रन्तनः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः। श्रीसम्मोहनतन्त्रे पार्वतीश्वर संवादे श्रीगोपालसहस्रनाम स्तोत्रम्।